या परय्यः वयं यत् पठितवन्तः तस्य पुनरावृत्तिं कुर्वन्ति वा? हिजो अस्ति पढेका श्लोकहरू भन्दै गर्नु होला। तावत् मित्राणि आगच्छन्ति, प्रतीक्षां कुर्मः। कृष्ण नमो नमः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। नमो नमः। सर्वेभ्यः अद्यतन अस्माकं संस्कृतसम्भाषणकक्षायां हार्दं स्वागतम् अस्ति। नेपाल आन्तर्जालिकविद्यालयद्वारा सञ्चालितायाम् अस्यां कक्षायां वयं तत्र संस्कृतभाषायाः विभिन्नानाम् अंशानाम् अभ्यासक्रमे तत्र भूतकालस्य अभ्यासं कृतवन्तः न वा? अद्य वयं ततः अग्रे कश्चन नूतनपाठस्य अभ्यासम् अद्य कुर्मः। वयं सर्वे मिलित्वा अग्रे पठामः। यः वयं कियत् पठितवन्तः, एतावत् अभ्यासं कृतवन्तः किल? प्राणादपि संस्कृतिः श्रेष्ठा इति पाठः। अयं पाठः विषये वयं यः विचारं कृतवन्तः न वा? अद्य वयम् इतः अग्रे गच्छामः। यहाँसम्म पढेको हो हामीले हिजो? हिराजी का अस्ति रितेश? हजुर यसै बेला लाइन गएको। हजुर यो चाहिँ पढिरहेको छु। के पढ्दै गर्दा लाइन गयो? हजुर ए लाइन गयो, तर मैले यसको भिडियो कम्प्लिट गरेर हजुर भिडियो राख्नु भएको छ। अस्तु, एकवारम् एकं कार्यं कुर्मः। भवतां मध्ये एकः पुनः एतत् पठन्तु, अनन्तरं वयम् अग्रे अभ्यासं कुर्मः। समीचीनम्? अस्तु। इन्द्रदेवजी, हिराजी, पुरुष अर्याल आगतवान्। पुरुषजी, भवान् पठति वा एकवारम्? अस्तु गुरु।
यो पाठलाई हजुर मजाले वाचन गरौँ त। भवान् पठतु, अन्ये श्रवणं कुर्वन्तु, तत्पश्चात् अग्रे वयम् अभ्यासं कुर्मः। समीचीनम्? अस्तु, पठतु, आरम्भः कर्तव्यः। प्राणादपि संस्कृतिः श्रेष्ठा। प्राणादपि संस्कृतिः श्रेष्ठः। पूर्वं श्रीहर्षः भारतस्य चक्रवर्ती आसीत्। तस्मिन् काले ह्युयेन्त्साङ्ग् नामः चीनादेशीयः यात्री भारतम् आगतवान्। सः भारते अनेकेषु स्थलेषु अटितवान्, जनानां व्यवहारं ज्ञातवान्, भारतीय संस्कृतिम् अवगतवान्, विविधान् धर्मग्रन्थान्, विविधानि ऐतिहासिकवस्तूनि च संगृहीतवान्। सः स्वदेशगमनतः पूर्वं हर्षचक्रवर्तिनं दृष्टवान्, तं स्वानुभवं निवेदितवान्, तस्मै कृतज्ञतां समर्पितवान्। हर्षः अपि तं सम्मानितवान्, तस्मै अनेकान् उपहारान् दत्तवान्। तस्य प्रयाणाय नौकां व्यवस्थापितवान्, रक्षणार्थं 20 योधान् अपि प्रेषितवान्। प्रयाणारम्भसमये हर्षः योधान् उद्दिश्य उक्तवान्, भो भटा, एतस्यां नौकायां विविधाः भारतीयार्थग्रन्थाः सन्ति, अनेकानि ऐतिहासिकवस्तूनि च सन्ति। एतानि भारतीयसंस्कृतेः प्रतीकानि अमूल्यानि च। अतः एतेषां ग्रन्थानां वस्तूनां च रक्षणं भवतां कर्तव्यम् इति। ततः सर्वे नौकायाम् उपविष्टवन्तः, नाविकाः नौकां चालितवन्तः। अनेकदिनपर्यन्तं ते सुखेन प्रयाणं कृतवन्तः। एकस्मिन् दिने ते समुद्रे अकस्मात् उत्पन्नस्य चण्डमारुतस्य प्रभावम् अनुभूतवन्तः। नौका दोलायमाना अभवत्। सर्वे अपायशङ्कां प्राप्तवन्तः। भीतः प्रधाननाविकः उक्तवान्, भो, नौकायाः भारः अधिकः अस्ति। झटिति एतानि पुस्तकानि ऐतिहासिकवस्तूनि च समुद्रे क्षिपन्तु, स्वप्राणान् रक्षन्तु। पठामः, पठित्वा अभ्यासं कुर्मः। सः स्वदेशगमनतः पूर्वं हर्षचक्रवर्तिनं दृष्टवान्, तं स्वानुभवं निवेदितवान्, तस्मै कृतज्ञतां भारतीयसंस्कृतिम् अवगतवान्, विविधान् धर्मग्रन्थान्, विविधानि ऐतिहासिकवस्तूनि च संगृहीतवान्। सः स्वदेशगमनतः पूर्वं हर्षचक्रवर्तिनं दृष्टवान्, तं स्वानुभवं निवेदितवान्, तस्मै कृतज्ञतां समर्पितवान्। हर्षः अपि तं सम्मानितवान्, तस्मै अनेकान् उपहारान् दत्तवान्। तस्य प्रयाणाय नौकां व्यवस्थापितवान्, रक्षणार्थं 20 योधान् अपि प्रेषितवान्। प्रयाणारम्भसमये हर्षः योधान् उद्दिश्य उक्तवान्, भो भटा, एतस्यां नौकायां विविधाः भारतीयधर्मग्रन्थाः सन्ति, अनेकानि ऐतिहासिकवस्तूनि च सन्ति। एतानि भारतीयसंस्कृतेः प्रतीकानि अमूल्यानि च। अतः एतेषां ग्रन्थानां वस्तूनां च रक्षणं भवतां कर्तव्यम् इति। ततः सर्वे नौकायाम् उपविष्टवन्तः, नाविकाः नौकां चालितवन्तः।
अनेकदिनपर्यन्तं ते सुखेन प्रयाणं कृतवन्तः। एकस्मिन् दिने ते समुद्रे अकस्मात् उत्पन्नस्य चण्डमारुतस्य प्रभावम् अनुभूतवन्तः। नौका दोलायमाना अभवत्। सर्वे अपायशङ्कां प्राप्तवन्तः। भीतः प्रधाननाविकः उक्तवान्, भो, नौकायाः भारः अधिकः अस्ति। झटिति एतानि पुस्तकानि ऐतिहासिकवस्तूनि च समुद्रे क्षिपन्तु, स्वप्राणान् रक्षन्तु इति। तदा योधनाविक उक्तवान्, योधा, एष अस्माकम् अग्निपरीक्षाकालः। धर्मग्रन्थानाम् ऐतिहासिकवस्तूनां तद्द्वारा भारतीयसंस्कृतेः च रक्षणम् अस्माकम् आद्यं कर्तव्यम्। तदर्थं सर्वे सज्जा भवन्तु। प्राणसमर्पणेनापि कर्तव्यं पालनीयम् इति। नायकस्य वचनं श्रुत्वा सर्वे योधा झटिति एकैकशः तृणमिव स्वशरीरम् एव समुद्रे क्षिप्तवन्तः। संस्कृतेः रक्षणार्थं स्वप्राणान् एव समर्पितवन्तः। अत्याश्चर्यकरम् एतत् दृश्यं दृष्ट्वा ह्यूयन् नेत्राभ्याम् अश्रूणि स्रावितवान्। अस्तु, तर्हि अस्य पाठस्य पारायणं वयं कृतवन्तः। प्राणादपि संस्कृतिः श्रेष्ठा इति पाठः यः अपि वयं पठितवन्तः, अद्यापि पुनः एकवारं पठितवन्तः। अतः परं वयम् अस्य पाठस्य अभ्यासान् पश्यामः किल। पाठं पठित्वा अत्र भूतकालस्य कृते तवतु प्रत्ययः तथा च लङ्लकारस्य प्रयोगाः सन्ति। यथा कृतज्ञतां समर्पितवान्, समर्पण करे, अनेकान् उपहारान् दत्तवान्, दिए, नौकां व्यवस्थापितवान्, व्यवस्थित करे, प्रेषितवान्, पठाए, अस्ति न वा भूतकालस्य प्रयोगः न वा। योधान् उद्दिश्य उक्तवान् बने एवं रीत्या भूतकालस्य अभ्यासं कृत्वा तस्य प्रयोगं कृत्वा पुनः पाठं पठितवन्तः। अयं पाठः तत्र कथा एव नास्ति, कथा काल्पनिकी कथा नास्ति, सत्यघटना अस्ति। तत्र पूर्वस्मिन् समये विदेशात् भारतभ्रमणाय, नेपालभ्रमणाय अथवा अस्माकं पूर्वीयप्रान्तस्य भ्रमणाय विश्वस्य भिन्नभिन्नस्थानेभ्यः जनानाम् आगमनं भवति स्म न वा। ते अत्र आगत्य विविधानां शिक्षाणां, शास्त्राणां, साहित्यानां च अध्ययनं कुर्वन्ति स्म। तद्वारा संस्कृतशास्त्रस्य, भारतीयज्ञानसम्पदः ज्ञानं विश्वे सर्वे प्राप्नुवन्ति स्म। सबैले विश्वका मान्छेहरूले यहाँ आएर, भारत आएर काशी बसेर, त्योभन्दा अझै पहिला जब नालन्दा विश्वविद्यालयहरू थिए तक्षशिला, तस्मिन् समयमा आएर पढ्ने लाने गर्थे भन्ने इतिहास साक्षी छ। तर्हि अस्य पाठस्य अध्ययनं कृत्वा इदानीं वयम् अभ्यासं कुर्मः। समीचीनम्। अत्र भाषाभ्यासः अस्ति अस्माकं। भाषाभ्यासक्रमे प्रश्नकरणम्, उत्तरलेखनं, स्वभावप्रकटनम् इत्यादिकं कर्तव्यं भवति अस्माभिः। तर्हि अत्र एतेषाम् उत्तराणां प्रश्ननिर्माणं कुर्वन्तु। अत्र उत्तराणि सन्ति, भवन्तः प्रश्ननिर्माणं कुर्वन्ति। समीचीनं। यथा पूर्वं श्रीहर्षः भारतस्य चक्रवर्ती आसीत्। पूर्वं पहिले श्रीहर्षः भारतस्य चक्रवर्ती आसीत्, भारत देश का चक्रवर्ती थिए। प्रश्न निर्माणं कुर्वन्तु। कथं?
एकम् अहं वदामि, एउटा म भन्छु, तत्पश्चात् भवन्तः प्रश्ननिर्माणं कुर्वन्ति। समीचीनं। पूर्वं श्रीहर्षः भारतस्य चक्रवर्ती आसीत्। पूर्वं कः भारतस्य चक्रवर्ती आसीत्? पूर्वं कः कः को उत्तराय श्रीहर्षः। समीचीनं। पूर्वं कः भारतस्य चक्रवर्ती आसीत्। अस्तु, द्वितीयं वाक्यम् अहं पठामि, भवन्तः प्रश्ननिर्माणं कुर्वन्तु। यत् साङ्गः भारतम् आगतवान्। कः भारत वदन्तु। कः भारतम् आगतवान्? कः भारतम् आगतवान्? समीचीनं। कः आगतवान्? यत् साङ्गः आगतवान्। प्रश्ननिर्माणे क, कं, केन, कस्मै, कस्मात्, कस्य, कस्मिन् एवं रीत्या कर्तव्यम्। स्त्रीलिङ्ग छ भने का, कां, कया, कस्यै, कस्याः, कस्याः, कस्याम् एवं रीत्या प्रश्ननिर्माणं कुर्वन्तु। समीचीनं। सः जनानां व्यवहारं दृष्टवान्। वदन्ति वा? सः जनानां व्यवहारं दृष्टवान्। किं जनानां व्यवहारं दृष्टवान्? सः जनानां कः जनानां व्यवहारं दृष्टवान्? पुनः वदन्ति वा? सः जनानां व्यवहारं दृष्टवान्। किं भवति? कः जनानां व्यवहारं दृष्टवान्? कस्मै कृतज्ञतां समर्पितवान्। कस्मै कृतज्ञतां समर्पितवान्। वदन्तु। दातुं प्रारम्भे अग्रे आगतं वा? पृष्ठसङ्ख्या कियत् कति आसीत् अस्माकम्? कथं प्रारम्भे आगच्छति? अस्तु, अत्र अस्ति पाठः। वदन्तु। तस्मै कृतज्ञतां समर्पितवान्। क, कं, केन, कस्मै, कस्मात्, कस्य, कस्मिन् एवं प्रश्नः भवति सप्तविभक्तिषु। कस्मै कृतज्ञता समर्पितवान्। कस्मै कृतज्ञतां समर्पितवान्। समीचीनं। पञ्चम, नौकायाः भारः अधिकः अस्ति। कः भारः अधिकः अस्ति? कः भारः? सम्यक् अस्ति वा? अन्ये वदन्तु, प्रयत्नं कुर्वन्तु। विराजी वदति। कः भारः अधिकः अस्ति? नौकायाः किम् अधिकः अस्ति? नौकायाः कः अधिकः अस्ति इत्यपि प्रश्नः भवति। परन्तु नौकायाः उत्तरं कथम् आगच्छेत्? नौकायाः, नौका शब्द स्त्रीलिङ्गी अस्ति, षष्ठी एकवचने नौकायाः। पुनः किं शब्दलाई षष्ठी एकवचन बनाउनुस् त स्त्रीलिङ्गमा? पता कुर्वन्तु। नौकायाः भारः अधिकः अस्ति। कस्य पुल्लिङ्गे स्त्रीलिङ्गे? वदन्तु। कस्याः नौकायाः कस्याः भारः अधिकः अस्ति? समीचीनं। कस्याः
ततः सर्वे नौकायाम् उपविष्टाः। वदन्तु। तस्याः भारः अधिकः अस्ति। नौकायाः भारः अधिकः अस्ति। ततः सर्वे नौकायाम् उपविष्टाः। त्यसपछि सबै नौकायां नाउमा उपविष्टाः बसे। प्रश्न कुर्वन्तु। कुत्र सर्वे नौकायाम् उपविष्टाः। कुत्र सर्वे किञ्चित् अलिअलि अलिक मिलो अझै प्रयत्न गरौँ। पुनः प्रयत्न कुर्वन्तु। वदन्तु वदन्तु। ततः सर्वे नौकायाम् उत्तर आउने गरी प्रश्न किं भवति? कस्याम् उपविष्टाः। ततः सर्वे कस्याम् उपविष्टाः। सुन्दरं सुन्दरं। ततः सर्वे कस्याम् उपविष्टाः? नौकायाम् उपविष्टाः। कस्याम् इति प्रश्नः अत्र। उत्तमं पुरुषवर्य, धन्यवादः। सप्तमवाक्यं पश्यामः। हर्षः योद्धान् उद्दिश्य उक्तवान्। हर्षले योद्धाहरूलाई लक्ष्य गरेर भने। वदन्तु। हर्षः योद्धान् उद्दिश्य उक्तवान्। कः प्रश्नः भवति? कः योद्धान् उद्दिश्य उक्तवान्। वदन्तु। कः योद्धान्। हर्षः के उद्दिश्य उक्तवान्। सुन्दरम्, उत्तमः प्रयासः। लघु दोषः। अग्रे गच्छामः। हर्षः कान् उद्दिश्य उक्तवान्। हर्षः कान् उद्दिश्य उक्तवान्? योद्धान् उक्तवान् अथवा कः योद्धान् उद्दिश्य उक्तवान्? कः योद्धान् उद्दिश्य उक्तवान्? हर्षः योद्धान् उद्दिश्य उक्तवान्। सः ऐतिहासिक वस्तूनि सङ्गृहीतवान्। वदन्तु। उनले ऐतिहासिक वस्तुहरू भेला गरे। वदन्ति वा? कः ऐतिहासिक कः ऐतिहासिक वस्तूनि सङ्गृहीतवान्? कसले ऐतिहासिक वस्तु सङ्ग्रह गर्यो? कः ऐतिहासिक वस्तूनि सङ्गृहीतवान्? उत्तमम्। अनेकदिनपर्यन्तं ते सुखेन प्रयाणं कृतवन्तः। धेरै दिनसम्म उनीहरू आनन्दले यात्रा गरे। प्रयाणं भनेको यात्रा है। वदन्तु, प्रश्न कुर्वन्तु। किं ते सुखेन प्रयाणं कृतवन्तः? कुत्र दिनपर्यन्तं ते सुखेन प्रयाणं कृतवन्तः। प्रयत्नं कुर्मः। सम्यक् अस्ति। कुत्र दिनपर्यन्तं ते सुखेन। अत्र अनेकदिनपर्यन्तं कदा पर्यन्तं ते सुखेन प्रयाणं कृतवन्तः इति प्रश्नः। पुनः अपर प्रश्न। अनेकदिनपर्यन्तं के सुखेन प्रयाणं कृतवन्तः? अनेक दिनसम्म कसले आनन्दले यात्रा गरे? अनेक दिनपर्यन्तं के? ते उत्तर आउनको लागि के प्रश्न गर्ने हो? अनेक दिनपर्यन्तं उत्तर ल्याउनलाई कदा पर्यन्तं ते सुखेन प्रयाणं कृतवन्तः इति कुर्वन्ति। सम्यक् अस्ति। योधाः संस्कृतेः रक्षणार्थं स्वप्राणान् समर्पितवन्तः।
योद्धाहरूले संस्कृतिको रक्षाका लागि सब प्राणान् समर्पितवन्तः, आफ्नो प्राण नै समर्पण गरिदिए। प्रश्न कुर्वन्तु। कीदृशः संस्कृते रचनार्थ केः संस्कृते रचनार्थ स्वप्रामाण समर्पितवन्तः। सुन्दरम्। सुन्दरम्, उत्तमं, मधुरम्। अस्तु, अग्रे गच्छामः। वयम् अग्रे अभ्यासं कुर्मः। अत्र पश्यन्तु, परस्परं मेलयन्तु, जोडा मिलाउ इति किं जानन्ति? परस्परं मेलयन्तु, परस्परं मेलयन्तु। अत्र प्रसङ्ग अस्ति, अत्र अर्थ अस्ति, अथवा तस्य प्रसङ्गस्य सन्दर्भे कः शब्दः तत्र भवति इति भवन्तः लिखन्तु। यथा अत्याश्चर्यकरम्, अत्यन्ते आश्चर्यपूर्णं किं दृश्यं। कुत्र अस्ति दृश्यम्? अत्र अस्ति। अत्याश्चर्यकरं दृश्यं। श्रीहर्षः, श्रीहर्षः चक्रवर्ती, श्रीहर्षः चक्रवर्ती, चक्रवर्ती सम्राट श्रीहर्षः आसीत्। सुन्दरम्। योत्साङ्गः वदन्तु। चीनदेशीये। योत्साङ्गः चीनदेशीये। नाविकः वदन्तु। योत्साङ्गः चीनादेशीये। नाविक। अग्रे वदन्तु। नाविकः योधा। योधा। उत्तमं। चीनदेशीयः। अग्रे वदामः। नाविकः, नाविकः, नाविकः मा चिन्ता भो। नाविकः इदानीं त्यजामः। विंशतिः। नाविकः अर्थ किं गुरु? नाविकः नाव चलाउने, नावको ड्राइभर, नाव चालकः, नौकायाः चालकः नाविकः, चालक। अस्तु, विंशतिः। 20 जना के 20 योद्धा। 20 योद्धा। विंशति योधाः। 20 योधाः। अमूल्यानि ऐतिहासिक वस्तूनि। ऐतिहासिक वस्तूनि। सन्दीप बराल जी को अलिक माइक अफ गर्नु होला। संस्कृत रक्षणं, संस्कृति रक्षणं कर्तव्यं, कर्तव्यं। नौका दृश्यं। दृश्यं। नौका डोलायमान। डोलायमाना, नौका हल्लिरहेको छ। एकस्मिन् दिने। एकस्मिन् दिने। उत्तमं। टिप्पणी पुस्तिकायां लिखन्तु, कपीमा लेख्नु होला है हजुरहरूले। अस्तु, अग्रे इदानीं पुनः वदामि अहम्। अन्ये कतिपय न जानन्ति। अत्याश्चर्यकरं दृश्यं। श्रीहर्षः, श्रीहर्षः चक्रवर्ती। योत्साङ्गः चीनदेशीयः। नाविकः भीतः, डराएको नाविकः, नाविकः भीतः। 20 योद्धाः। अमूल्यानि
ऐतिहासिकवस्तूनि संस्कृतिरक्षणं कर्तव्यम् कर्तव्यं नौका दोलायमाना एकस्मिन् दिने एक दिन अग्रे अभ्यासं पश्यामः अत्र पश्यामः एतेषां विरुद्धार्थकशब्दाः पाठे प्रयुक्ताः सन्ति। यी शब्दहरू जुन दिएको छ यहाँ यी शब्दहरूको विरुद्धार्थ माने विपरीत अर्थ आउने उल्टो अर्थ आउने पाठमा हामीले पढ्यौं पाठे वयं पठितवन्तः तान् चित्वा पाठं स्मृत्वा अथवा पाठं दृष्ट्वा भवन्तः अत्र लिखन्तु यथा नाशनं नाशनं उल्टो रक्षणं नाशनं रक्षणं समीचीनं परम कुर्वन्तु परम अगाडिको पाठ हेरेर हजुरहरूले गर्नुपर्छ है परम अपरम परम अपरम मन्दम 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 भनेको विस्तार हो मन्दम इत्यस्य किं भवति वदन्ति वा मन्दम वदामः गतिशीलः मन्दं गतिशीलं वा मन्दं अन्ये वदन्तु रितेश मन्दं भनेको विस्तार हो शीघ्रं किं मन्दं शीघ्रं दुःखेन सुखेन सुखेन अन्ते प्रारम्भे अन्ते प्रारम्भे तत्र पाठे किमस्ति पूर्वं अन्ते प्रारम्भे अपि भवति निन्दितवान् निन्दा गर्यो निन्दितवान् किं कृतवान् अनिन्दितवान् प्रशंसितवान् प्रशंसा गरे निन्दितवान् प्रशंसितवान् शोभनं तुच्छानि तुच्छहरू काम नदिने तुच्छानि वदन्तु तुच्छानि उत्तमानि अमूल्यानि स्थिरा स्थिरा दोलायमाना स्थिरा दोलायमाना उत्तमं ल पूर्वं भवन्तः स्वयं वक्तुं प्रयत्नं कुर्वन्तु पहिला हजुरहरू आफै भन्ने कोसिस गर्ने है तत्पश्चात् न अवगच्छन्ति बुझ्नु भएन भने पुनः अग्रे श्रवणं कर्तव्यं नाशनं रक्षणं परम अपरम मन्दं शीघ्रं दुःखेन सुखेन अन्ते आदौ पूर्वं निन्दितवान् प्रशंसितवान् तुच्छानि अमूल्यानि स्थिरा दोलायमाना एवं रीत्या परम अर्थ किम परम भनेको परको पर परमको अर्थ पर है परम शब्दस्य अर्थ पर अपरम भनेको ओर पूर्वम भनेको पहिले अस्तु इदानीं ल विपरीत हामीले अभ्यास गर्यौं अब समानार्थक गरौँ है समानार्थकं शब्दं चित्वा लिखन्तु सरलम् अस्ति भवन्तः शीघ्रं वक्तुं शक्नुवन्ति पश्यामः
योधाः महाराजाः सैनिकाः यात्रिकाः जनाः सैनिकाः योधाः सैनिकाः समीचीनम् अपायः अपायः किम् वायुवेगः वायुवेगः पुनः प्रयत्नं कुर्वन्तु अपायशङ्कां दृष्टवन्तः थियो नि त्यहाँ अपायशङ्का लागेर अपुपम अपुपम भनेको अपुङ्गो वायुवेग भनेको हावाको वेग आपत सुखम किन अपायः भनेको के हो गुरु? अपाय भनेको आपत अपाय भनेको आपत अपाय शङ्कां दृष्टवन्तः थियो नि त त्यहाँ है ल पूर्वम पहिले पुरा पूर्णतया गर्भ इदानीं किम् इदानीं त अहिले भइगयो नि अधुना पूर्वम पूर्णतया पूरा पूर्वम पूर्वतया पूर्वम पुरा पूर्वम पुरा पहिले पुरा एकः ग्रामः आसीत् पहिला एउटा गाउँ थियो तस्मिन् ग्रामे एकः कृषकः निवसति एवं प्रकारं झटिति झटिति क्षिप्तवन्तः वदन्तु शीघ्रं झटिति शीघ्रं मन्दं समुद्रे तृणं मन्दं विस्तारो समुद्रे समुद्रमा तृणं भनेको जहाज शीघ्रम् इति झटिति शीघ्रं समीचीनम् उपहारः पारितोषिकं समुद्रः रत्नाकरः समुद्रोद्दिरकूपारः समीचीनं शरीरं तृणं भनेको झार तृणं झार शरीरं गात्रं सुन्दरं शोभनं नेत्रं नयनं नायकः प्रमुखः मारुतः मारुतः वायुः अस्तु भवन्तः प्रयत्नं कृतवन्तः कतिपय छात्राः प्रयत्नं कृतवन्तः अहं पुनः अन्ते सर्वेषां कृते वदामि समीचीनं योधाः समानार्थक शब्द हामी छान्दैछौँ योधाः सैनिकाः अपायः आपत् पूर्वं पुरा झटिति शीघ्रं उपहारः पारितोषिकं पुरस्कार कसैलाई दिने उपहार समुद्रः रत्नाकरः शरीरं गात्रं गात्रं भनेको पनि शरीरं नेत्रं नयनं नायकः प्रमुखः मारुतः वायुः अस्तु अग्रे वयं लिखामः शुद्धवाक्यम् अस्ति उत अशुद्धवाक्यम् अस्ति इति तत्र वयं पश्यामः समीचीनं यत् वाक्यं शुद्धम् अस्ति तर्हि शुद्धे वाक्ये भवन्तः किं कुर्वन्तु समीचीनचिह्नं लिखन्तु अत्र वाक्यानि सन्ति शुद्धवाक्यानां पुरतः राइट समीचीनचिह्नं लिखन्तु अशुद्धवाक्यम् अस्ति चेत् त्यजन्तु समीचीनं यो हामीले यहाँ भाषा अभ्यास गरिसकेपछि फेरि हजुरहरूले कपीमा पनि लेख्नु होला मजाले भिडियो हेर्दै पुश गरेर अभ्यास गर्नुभयो भने भाषामा लाभ हुन्छ है आनन्देन अभ्यासं कुर्वन्तु आफ्नो समयमा संस्कृतेः रक्षणार्थं सर्वे स्वप्राणान् एव समर्पितवन्तः
समीचीनम संस्कृति को रक्षा का लागि सबैले आफ्नो प्राण दिए उत्तम समीचीनम राइट यत् सांगः भारते बहून् जनान् संगृहीतवान् असमीचीनं बहुत जनान् संगृहीतवान् मान्छेहरू भेला गरेर किन संगृहीतवान् छ वदन्ति वा किन संगृहीत ऐतिहासिक वस्तूनि संगृहीतवान् ल भटाः भटाः भनेको योधाः ल योधा भटाः समुद्रे पतितुं भयम् अनुभूतवन्तः समुद्रे पतितुं भयम् अनुभूतवन्तः सम्यक् असमीचीनं भयम् अनुभूतवन्तः किम् अनुभूतवन्तः प्राणादपि अस्माकं संस्कृतिः एव श्रेष्ठा इति विचारं कृत्वा ते शरीरं तृणम् इव मत्वा समुद्रे कूर्दितवन्तः है अस्तु चतुर्थं वाक्यं पश्यामः सर्वे अग्नौ स्वशरीरं पातितवन्तः अग्नौ सबैले आगामा आफ्नो शरीर फ्याँके सर्वे सैनिकाः अग्नौ स्वशरीरं पातितवन्तः सम्यक् अस्ति समीचीनम् असमीचीनं न समीचीनं समीचीनं सर्वे कुत्र स्वशरीरं पातितवन्तः वदन्ति वा समुद्र सर्वे समुद्रे कुत्र समुद्रे स्वशरीरं पातितवन्तः श्रीहर्षः कः श्रीहर्षः स्वानुभवं निवेदितवान् कृतज्ञतां च समर्पितवान् सम्यक् समीचीनं समीचीनम् अनुभवं निवेदितवान् भारतम् एतादृशं सुन्दरम् अस्ति इति उक्तवान् कृतज्ञतां धन्यवादं च स समर्पितवान् सुन्दरं समुद्रमध्ये यत् सांगः सर्वान् समुद्रे पतन्तु इति उक्तवान् समुद्रमा यत् सांगले सबैलाई समुद्रमा हान्थाला भने अरे उक्तवान् सर्वान् समुद्रे पतन्तु इति उक्तवान् न समीचीनं स किम् उक्तवान् कः उक्तवान् समुद्रे पतन्तु इति कः उक्तवान् वदन्तु शास्त्राणि नाविका न योधनाविकः उक्तवान् नाव चलाउनेले भनो नायकः उक्तवान् भवन्तः वस्तूनि समुद्रे क्षिपन्तु इति सः उक्तवान् सुन्दरम् चीनयात्रिकः भारतीयां व्यवहारं भारतीय संस्कृतिं च अवगतवान् किम् संस्कृतिं व्यवहारं च अवगतवान् था पायो जान्यो स्पष्टम् अस्तु समीचीनम् नाविकस्य वचनं श्रुत्वा सर्वे स्वप्राणान् रक्षितवन्तः वदन्तु नाविकस्य वचनं श्रुत्वा सर्वे स्वप्राणान् रक्षितवन्तः समीचीनं एवं वा प्राणान् रक्षितवन्तः आफ्नो प्राण बचाए नाविकस्य वचनं श्रुत्वा नाविको वचन सुनेर सबैले स्वप्राणान् रक्षितवन्तः आफ्नो प्राण रक्षा गरे किं कृतवन्तः न समीचीनं न समीचीनं ते स्वप्राणान् न रक्षितवन्तः ग्रन्थान् रक्षितवन्तः ग्रन्थहरू रक्षा गरे नाउमै छोडेर आफू चाहिँ समुद्रते कूर्दितवन्तः तृणमिव स्वशरीरं समुद्रे पातितवन्तः अस्तु उत्तमं धन्यवादः
ल एवं एकस्य उत्कृष्टस्य सुन्दरस्य पाठस्य पठनं वयं कृतवन्तः। एउटा राम्रो मिठो पाठ हामीले पढ्यौँ। इदानीं वयं सुभाषितं पठामः। एकं सुन्दरं सुभाषितं पठामः। किं पठामः? जातस्य हि ध्रुवो मृत्युः पठामः वा? जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। सुभाषितं किम्? जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। तस्माद् परिहार्ये अर्थे न त्वं शोचितुमर्हसि। भावार्थ यस्य जन्म भवति तस्य मरणं निश्चितं तथैव यस्य मृत्युः भवति तस्य पुनर्जन्म अपि निश्चितम्। अतः यः साधकः एवं जानाति सः चिन्तारहितः भवति। अस्तु सुभाषितम् अहं पठामि, तत्पश्चात् भवन्तः पठन्ति अनुवदन्ति। समीचीनं। माइक अफ गरौँ सबैले। सुभाषितं सुष्ठु भाषितं भगवद्गीतायाः अयं श्लोकः। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। भगवद्गीता द्वितीयोऽध्यायः 27 श्लोकः 27 श्लोक। अहं वदामि भवन्तः अनुवदन्ति। जातस्य हि ध्रुवो मृत्युः। वदन्तु। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। ध्रुवं जन्म मृतस्य च। तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युः। वदन्तु। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। ध्रुवं जन्म मृतस्य च। तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। अहं पूर्णां पंक्तिं वदामि। म पूरा लाइन भन्दैछु, ध्यान दिएर सुन्नु होला। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। तस्मादपरिहार्येऽर्थे, यहाँ अलिकति नजिक है। तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। अस्तु। भावार्थः यस्य जन्म भवति तस्य मरणं निश्चितं। यस्य जन्म भवति, जसको जन्म हुन्छ तस्य मरणं निश्चितं, त्यसको मरण निश्चित छ। तथैव यस्य मृत्यु भवति तस्य पुनर्जन्म अपि निश्चितं, त्यसको पुनर्जन्म पनि निश्चित छ। अतः यह साधकः एवं जानाति, जुन साधकले यो कुरो बुझ्दछ, जान्दछ, सः चिन्तारहित भवति। त्यो चिन्तारहित हुन्छ। जन्म कस्य भवति?
शरीरस्य जन्म भवति, मरणं कस्य भवति, शरीरस्य मरणं भवति। देही इत्यस्य वृत्तिको जन्म हुँदैन, अतः तस्य मृत्यु अपि न भवति। समीचीनम्। अस्तु, भवन्तः श्लोकं वदन्तु। गुरु हेलो गुरुजी। हजुर, त्यो तस्मादि परिहार र आयो नि आउँछ र त्यसले फर्मुला छ। यो यको माथि एकारमा जुन रेप छ नि, हजुर, त्यसलाई आदि रको उच्चारण कार्यम भन्दा पनि यको माथि रेप छ कि छैन, कार्य भन्दा। हजुर हजुर, हार्य हार्ये हो नि त, हजुर हजुर, हार्ये रेपको उच्चारण हो त्यो। अनि अर्थ भन्दा रेप हो, अर्थे हार्ये तर साइलेन्स आयो। चाहिँ साइलेन्स छ, यहाँ सन्धि भएको छ। तस्माद परिहार्येर्थे, अर्थै भन्न पाइँदैन है। तस्माद परिहार्येर्थे इति वदन्तु। लु भनौँ त, कः वदति वदतु। तस्माद परिहार्येर्थे, पालै पालो वदन्तु। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मा परिहार्यर्थे न त्वं सुखितुर्महर्षि। वदन्तु अग्रे अन्ये। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्माद् परिहार्यर्थे त्वं सुखितुर्महर्षि। वदन्तु अन्ये, वदन्तु क्रमेण। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्माद् परिहार्यर्थे न त्वं शोचितुमर्हसि। जातस्य हि मृत्युर्ध्रुवं जन्म मृतस्य तर परिहार्यर्थे न त्वं शोचितुमर्हसि। उत्तमं, वसन्ति सम्यक् उक्तवती। अन्ये वदन्तु। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्माद् परिहार्यर्थे न त्वं शोचितुमर्हसि। उत्तमं। यो तस्माद् परिहार्यर्थे भनेर यो जुन यो साइलेन्ट भएकोमा त्यस्तो हुन्छ गुरु। त्यो हजुर, साइलेन्ट भएकोमा त्यस्तो यो अलाई यस्तो लेखिन्छ। त्यो साइलेन्ट भएकोमा त्यो पूर्व रूप सन्धि हुन्छ कि व्याकरणमा, त्यहाँ पूर्व रूप सन्धि भएकोमा खण्डकारको एसलाई खण्डकार भनिन्छ। चिह्नं तत्र तिष्ठति, त्यो चिन्ह अप्सनल हो, नराखे पनि हुन्छ, राख्दा सजिलो हो बुझ्नुको लागि भनेर है। हजुर गुरु, त्यो यसले सन्धि गरेको भनेर त्यो चिन्ह राखिन्छ। सन्धि गरेको, पूर्व रूप सन्धि भएको भन्ने चिन्ह हो त्यो है। त्यसको कुनै अर्थ हुन्छ गुरु? त्यसको अर्थ हुँदैन, त्यही थाहा पाउन सजिलो हुन्छ। पूर्व रूप भएको हो या अकार सन्धि छ, पुरुष अर्थ अपरिहार्य अर्थै हो भनेर सजिलोको लागि। त्यो अकार सन्धिमा मात्रै लेखिन्छ कि अरूमा पनि लेखिन्छ? अकार सन्धिमा मात्रै लेखिन्छ। हजुर। श्लोकं पठन्तु। पठन्तु पठन्तु, कुत्र गच्छन्ति? भगिनी वदतु, चन्द्रा भगिनी वदतु। चन्द्रकला देवीजी।
वदन्तु जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्ममितस्य च तस्मात्परिहार्यर्थे न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। उत्तमं, समीचीनम्। अग्रे अस्तु, भवतां सर्वेषां कल्याणं भवतु। परमात्मा श्रीकृष्णः सुबुद्धिं दद्यात्। जयतु संस्कृतं, जयतु नेपालदेशः, जयतु प्राणनाथः। नमो गुरु नमो नमः। गुरु गुरु अस्मिन् प्रश्नः अस्ति वा? करोतु, भवान् पृच्छतु। कः प्रश्नः अस्ति? गतदिने पाठ चल धातु अचलत त्यो भूतकालमा भएन गुरु? हो, अचलत भूतकालमा। चलती वर्तमान काले, अचलत भूतकाले चल्यो। चलितवान पनि भूतकाल हो नि, चलितवान पनि भूतकाल, अचलत पनि भूतकाल। चलितवान र अचलतमा फरक चाहिँ के एउटा नपुंसकलिङ्ग एउटा पुल्लिङ्ग हो कि कस्तो? होइन, त्यसको रूपको प्रक्रियामा फरक हो। चलितवानमा सुबन्त भयो हैन। त्यसको के हुन्छ भने धातुबाट प्रत्यय कृत प्रत्यय लाग्यो तवतु। कृत प्रत्यय लागेपछि सुबन्त प्रातिपदिक बन्द छ। अब अलिकति व्याकरणका या नियमका कुरा आउँदछन् र त्यो चलितवान चलितवन्तौ चलितवन्तः भवान भवन्तौ भवन्ततिर गयो हो। अब त्यो भनेको पुल्लिङ्गमा स्त्रीलिङ्गमा हुने भयो। चलितवान चलितवती हुने भयो भने अचलत चाहिँ यता क्रियामा आयो। अचलत भनेको चल्यो। अब बालकः पनि अचलत, बालिका पनि अचलत। अब वानवाला भन्ने हो भने चाहिँ बालकः चलितवान, बालिका चलितवती। ल, अर्थ एउटै हो पुरुषजी। अनि किन दुईवटा बनाउनु? एकदम पढेको भए भइहाल्थ्यो नि भन्ने सन्देह हुँदा चाहिँ सन्देह भयो नि त कि चलितवान मात्रै पढाउनु कि अचल मात्रै पढाउनु भन्दा होइन। शास्त्रमा दुईटै प्रयोग भएको हुनाले दुईटै जान्नु पर्दछ। समीचीन? दुईटै ठीक हुन्छ हैन? एउटै दुईटै ठीक हुन्छ। दुईटै प्रयोग भइरहेका हुन्छन्। पुराण हुँदो, श्लोक हुँदो, कतै वान वाला हुन्छ भने कतै अगच्छत वाला प्रयोग भएको हुन्छ। र हामीले दुईटै खाले यही गर्नुपर्छ भन्ने हुँदैन हैन? हुँदैन। बोल्दा हामी अप्सनल अहम गतवान भन्न पनि मिल्यो, अहम अगच्छम भन्न पनि मिल्यो। त्यहाँ तपाईँ फ्री, स्वतन्त्र। ल, अस्तु, धन्यवाद। अस्तु, शुभम।